पुरुषेण विशा देवाज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मशरद्दविः सप्तास्यासन् परिजयः त्रिसप्तसमितकृताः देवाज्ञन्तन्मान अबद्धं पुरुषं पशो तं यज्ञं प्रैष पोषन् पुरुषं जातमग्रतः तेन देवा अयजन्त साज्या ऋषयच्चये तस्मात् जाता सर्ववृतः संवृतं पुरुषदाज्यं पशो गुस्तागुच्चक्रे वायुव्यान् आरण्यान् ग्राम्याच्चये तस्मात् जाता सर्वतः रुचः सामान्य जिज्ञरे चन्दागं जिज्ञरे तस्मात् यतस्तस्मात् जायता तस्मादस्वा जायन्त एके जोभया ततः गावो जिज्ञे तस्मात् जाता अजायन् यत्पुरुषं पश्यतुः कतिदा व्यकल्पयन् मुखं किमस्य गौ बाहु कावोरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृताः ऊरु तदस्य द्वैषः पश्यागुं शूद्रो अजावयः चन्द्रमा मनसो जातः चक्षो सूर्यो अजायन्त मुखादिन्द्रस्याग्निश प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं श्रीविष्णोर्जौ समवर्तत तस्य त्वष्टा विद्युद्रुमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं मां तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानं व्रते भवति नान्यपन्था विद्यते अयनाय प्रजापतिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा प्रजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वयो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्म्यं जनयन्त देवाग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे ईचते लक्ष्मी च पत्नौ अहोरात्रे पार्श्वे नक्षत्राणि रोपम् अश्विनौ व्याप्तम् इष्टं मनिषान मम मनिषान सर्वं मनिषान ॐ तच्चम्योरावृणीमहि गातं विज्ञाय गातं विघ्नपतिये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातवेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः।